श्री लक्ष्मी नृसिंहादि सुप्रभातम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। श्रीमान् रामानुजार्यो यतिपतिरखिलान् त्रातु कामस्वशिष्यान्। भाष्यं शारीरकार्थप्रकटनमकरोत् बाह्यसिद्धान्तभेत्ता। यस्तस्मिन् क्षुभ्यमाणे कथककुलवचो वज्रपातैः स भूयः साक्षादुत्प्रेक्ष्यमाणो भवदिति जयतात् श्रीनिवासो यतीन्द्रः। तव सुप्रभातमरुणाब्जलोचने तरुणेन्दुबिम्बवदनेघमोचने शरणागतार्तिहरणाय दीक्षिते करुणारसौघवरुणालये क्षिते। तव सुप्रभातममरेन्द्रसुन्दरी करपल्लवान्तकलितोरुमालिनी क्षणरुक्सहस्रतुलिताङ्गसौभगे कनकाञ्चितोरुमणिकुण्डलाञ्छिते। तव सुप्रभातमसुरारिवल्लभे निजवल्लभाङ्कसरसी सरोरुहे करपल्लवात्तजलजातकुट्मले रविकोटिभासि कुरुविन्दमौलिके। तव सुप्रभातमखिलार्तिभञ्जनी प्रणतार्तभक्तजनचित्तरञ्जनी वरतापनीय विदितात्मवैभव प्रियवक्त्रचन्द्रसुचकोरलोचने। देवाश्चतुर्मुखपुरन्दरशङ्कराद्याः सिद्धाः सनातनसनन्दननारदाद्याः त्वामर्चितुं विविधपुष्कराश्चरन्ति लक्ष्मीनृकेसरि विभो तव सुप्रभातम्। देवो दिवाकर इह प्रथितप्रकाशो दिव्यैः करैस्त्वदनघाङ्घ्रियुगं सहस्रैः संवाहितुं वृषमुदेति हरेर्दिशायाम लक्ष्मीनृकेसरि विभो तव सुप्रभातम्। वेदाश्च सामयजुरादय आविभान्ति शब्दैरलक्षितगुणैः स्वगुणं स्तुवन्तः त्वल्लिङ्गनामगुणकीर्तनलब्धभावाः लक्ष्मीनृकेसरि विभो तव सुप्रभातम्। विप्रास्वनुष्ठितगरिष्ठगुणक्रियाद्याः स्नाता विशुद्धमनसो विमलैर्वचोभिः त्वां स्तोतुमद्य विविधैः प्रणताश्चरन्ति लक्ष्मीनृकेसरि विभो तव सुप्रभातम्। उच्चैश्रवस्तुलित एष विभाति तेष्वः स्तम्बे रमा मदजलाप्लुतगण्डदेशाः भृत्याश्च ते करयुगोद्धृतचामराद्याः लक्ष्मीनृकेसरि विभो तव सुप्रभातम्। धेनुः पुरन्दरपुरान्तरभूषणं सा त्वत्किङ्करत्वकरणाय धरामवाप्य त्वद्दृष्टिभावितसुधामसुधासुधाराम आकाङ्क्षते नरहरे तव सुप्रभातम्। भृत्योऽहमद्य यतिरूपमुपेयिवांस्ते पादाम्बुजद्वयपरीचरणाय यत्तः जागर्मि विश्वगुणनिर्मितनर्मशील लक्ष्मीनृकेसरि विभो तव सुप्रभातम्। वाराशिराजतनयानयनाम्बुजात माध्वीरसज्ञनयनाख्यमिलिन्दयुग्मम्। सञ्चारयाद्यविनतेषु तदीय भक्तिः सारग्रहाय नृहरे तव सुप्रभातम्। सह्यापगोत्तरतरङ्गविभङ्गसङ्गत्तुङ्गाङ्गशीतिममरुज्जडिमोत्तरङ्गे रङ्गे विहाय रुचिमत्र विराजसे त्वम् श्रीरङ्गनायक विभो तव सुप्रभातम्। नारायणाद्रिविसरद्विपुलस्रवन्ती निष्क्रान्तनिर्झरझलञ्झलगाढशब्दैः अस्पृष्टमानस इवात्र विहारकाङ्क्षी त्वं भासि वेङ्कटपते तव सुप्रभातम्। गोपीगृहान्तरुपकल्पितमन्थनात्तहय्यङ्गवीनहृतिकल्पितनृत्तजातम् अद्यापि तथ्यमिह कर्तुमिवासितादृग्रूपो यदूत्तमविभो तव सुप्रभातम्। इत्थं रमा नृहरिरङ्गधुरीण शेषशैलेश यादवकुलाधिपसुप्रभातम् भक्त्या परं व्यतनुताखिलसाधुभाव्यम् श्रीश्रीनिवासनिगमान्तयतिर्विशुद्धः। इत्थं रमा नृहरिरङ्गधुरीण शेषशैलेश यादवकुलाधिपसुप्रभातम् भक्त्या परं व्यतनुताखिलसाधुभाव्यम् श्रीश्रीनिवासनिगमान्तयतिर्विशुद्धः।